श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 92तमः सर्गः। रुधिरक्लिन्नगात्रस्तु लक्ष्मणः शुभलक्षणः बभूव हृष्टस्तं हत्वा शक्रजेतारमाहवे। ततः स जाम्बवन्तं च हनुमन्तं च वीर्यवान् सन्निहत्य महातेजान् तांश्च सर्वान् वनौकसः। आजगाम ततस्तीव्रं यत्र सुग्रीवराघवौ विभीषणम् अवष्टभ्य हनुमन्तं च लक्ष्मणः। ततो रामम् अभिक्रम्य सौमित्रिरभिवाद्य च तस्थौ भ्रातृसमीपस्थः इन्द्रस्येव बृहस्पतिः। निष्टनन्निव चागम्य राघवाय महात्मने आचचक्षे तदा वीरः घोरम् इन्द्रजितो वधम्। रावणेस्तु शिरच्छिन्नम् लक्ष्मणेन महात्मना न्यवेदयत रामाय तदा हृष्टो विभीषणः। श्रुत्वैतत्तु महावीर्यः लक्ष्मणेनेन्द्रजिद्वधम् प्रहर्षम् अतुलं लेभे रामो वाक्यमुवाचः। साधु लक्ष्मण तुष्टोऽस्मि कर्मणा सुकृतं कृतम् रावणेर्हि विनाशेन जितमित्युपधारय। सतं शिरस्युपाघ्राय लक्ष्मणं लक्ष्मीवर्धनं लज्जमानं बलात् स्नेहात् अङ्कम् आरोप्य वीर्यवान्। उपवेश्यतमुत्सङ्गे परिष्वज्यावपीडितं भ्रातरं लक्ष्मणं स्निग्धं पुनः पुनरुदैक्षत। शल्यसम्पीडितं शस्तं निःश्वसन्तं तु लक्ष्मणं रामस्तु दुःखसन्तप्तः तदा निःश्वसितो भृशम्। मूर्ध्नि चैनमुपाघ्राय भूयः संस्पृश्य च त्वरन् उवाच लक्ष्मणं वाक्यम् आश्वास्य पुरुषर्षभः। कृतं परमकल्याणं कर्म दुष्करकर्मणा अद्य मन्ये हते पुत्रे रावणं निहतं युधि। अद्याहं विजयी शत्रौ हते तस्मिन् दुरात्मनि रावणस्य नृशंसस्य दिष्ट्या वीरत्वया रणे। छिन्नो हि दक्षिणो बाहुः सहितस्य व्यपाश्रयः। विभीषणहनूमद्भ्यां कृतं कर्म महद्रणे अहोरात्रैः त्रिभिः वीरः कथञ्चिद्विनिपातितः। निरमित्रः कृतोऽस्म्यद्य निर्यास्यति हि रावणः बलव्यूहेन महता श्रुत्वा पुत्रं निपातितम्। तं पुत्रवधसन्तप्तं निर्यान्तं राक्षसाधिपं बलेनावृत्य महता निहनिष्यामि दुर्जयम्।
त्वया लक्ष्मण नाथेन सीता च पृथिवी च मे न दुष्प्रापाहते त्वद्य शक्रजेतरि चाहवे सतं भ्रातरमाश्वास्य परिष्वज्य च राघवः रामः सुषेणं मुदितः समाभाष्येदमब्रवीत् सशल्योऽयं महाप्राज्ञा सौमित्रिः मित्रवत्सलः यथा भवति सुस्वस्थः तथा त्वं समुपाचर विशल्यः क्रियतां क्षिप्रं सौमित्रिः स विभीषणः रुक्षवानरसैन्यानां शूराणां द्रुमयोधिनाम् ये चाप्यन्येऽत्र युध्यन्ति सशल्या व्रणिनस्तथा तेऽपि सर्वे प्रयत्नेन क्रियन्तां सुखिनस्त्वया एवमुक्तस्तु रामेण महात्मा हरियूथपः लक्ष्मणाय ददौ नस्तः सुषेणः परमौषधिम् स तस्यागन्धमाघ्राय विशल्यः समपद्यत तथा निर्वेदनश्चैव संरूढौ व्रणयेव च विभीषणमुखानां च सुहृदां राघवाग्नया सर्ववानरमुख्यानां चिकित्सां स तदाकरोत् ततः प्रकृतिमापन्नः हृतशल्यो गतव्यथः सौमित्रिः मुदितस्तत्र क्षणेन विगतज्वरः तथैव रामः प्लवगाधिपस्तदा विभीषणश्चर्क्षपतिश्च जाम्बवान् अवेक्ष्य सौमित्रिमरोगमुत्थितं मुदा ससैन्याः सुचिरं जहर्षिरे अपूजयत् कर्म स लक्ष्मणस्य सुदुष्करं दाशरथिर्महात्मा हृष्टा बभूवुः युधि यूथपेन्द्राः निपातितं शक्रजितं निशम्य इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 92तमः सर्गः।